मृत्यो मामृदङ्गमय ॐ लोकासमस्तासुखिनो भवन्तु ॐ लोका समस्तासुखिनो भवन्तु भवन्तु ॐ पूर्णमदः पूर्णमिदं पूर्णस्य पूर्णमादाय पुनविदावशिष्यते <laughs> ॐ शान्ति शान्ति शान्तिः ॐ तत्सत् श्रीनारायणगुरुवर्पणमस्तु परिवृत्तपत्रकमले दिव्ये जगत्कारणं विश्वोत्कीर्णमनेकदेहनिलयं स्वच्छन्दमानन्दकम् आद्यन्तैगमखण्डचित्खनरसं पूर्णं ह्यनन्दं शुभम् प्रत्यक्षाक्षरविग्रहं गुरुपदं द्यायेद्विभुं शाश्वतम् ॐ श्रीनारायण परमगुरवे नमः ॐ संसारतापशमनाय नमः ॐ मनुष्यविग्रहाय नमः ॐ सत्त्वगुणोत्तमाय नमः ॐ प्रहृष्टात्मने नमः ॐ वीरराग नमः ॐ अव्ययाय नमः ം നിർമ്മായ നമ ഓം നിഗമാന്ധ്യാ നമ ഓാനവർത്തി ലോക ഓ സച്ചിദാനന്ദസ്വ നമ അഗ്രാഹ്യായം ദേത്മബുദ്ധി നിഹന്ദ്രേ നമ നാശിദാശേഷ കൽമക്തിയുക്ത സ്ഥൂല സൂക്ഷ്മ ശരീരാതിരിക്ത

ഓം സർവജ്ഞായ നമ ഓം സർവശക്തായ ഓം സർവശക്ത ഹരണായ ആനന്ദയക ഓം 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 വാസ്തവ ജാന തൃപ്തൂപ ജഡബോധ ഓം സത്യ ജ്ഞാനദാനോത്കർഷായ ഓം അജ്ഞാന വിനശദ വിജ്ഞാ നമ ഓം ഭിക്ഷ വിഭക്തേം യഥാർത്ഥ ജാന ഓം ഭ്രാന്തി ഓം വിപരീത ഗതിഹന്ദ്രേ ഓം സത്യമാർഗ പ്രായ ഗായ നമ ഓം ഭക്തമോദ പ്രദായം പൂർണാദ്വൈത പരബ്രഹ്മവിദേ നമ

ഓം ഇന്ദ്രിയമ ഓ ആത്മാനന്ദ വിലീനത്മനേ നമ ഓം നിഷ്കളാത്മനേ നമ ഓം ഓം ഹിതായം ഭവാർണവായ ഭർണമ ഓം നിശ്ചലമിന്നു ബോധീനായ നമ ഓം ശൈവാദിമേദർ കലാ നമ ഓം മോക്ഷോപദേശപ്രദായം ദുരാശാദുർഗുണ ദൂരാം ജന്മകാരണ പ്രദർശക ॐ त्रिकालज्ञाय नमः ॐ निरावरणछेदसे नमः ॐ योगीन्द्रवर्याय नमः ॐ गृभार्द्र नमः ॐ अघौघनाशकाय नमः ॐ प्राग्भावादिसाक्षणे नमः ॐ शिष्याब्जभास्कराय नमः ॐ अज्ञानान्ध नमः ॐ क्षणभङ्गषय नमः ॐ कामादिजन्यूरुदेह बोधाय नमः ॐ नित्यात्मने ॐ प्रकाशक नित्यात्मबोधाय नमः ॐ अज्ञजन्म निष्फलबोधाय नमः ॐ दर्शनमात्रभगवध्यानवासनप्रदायकाय नमः ॐ देहमोहविनिर्मुक्ताय नमः

ॐ अखण्ड वस्तुज्ञाय नमः सर्वोत्तम सुगदाय नमः ॐ स्नेहस्वरूपाय नमः संसारलोकभिषे नमः ॐ ब्राह्मण नमः ॐ स्वयं प्रकाशाखण्डरूपाय नमः ഓം സത്യഗിരേ നമ ഓം ശിവായ ഓം സമ്പൂർണ ചൈതന്യാം സ്വാത്തമനസ്ക ഓം ഓം ധർമ്മ സംസ്ഥാപക

चिदानन्दस्वरूपाय नमः अखण्ड सचिदानन्दस्वरूपाय नमः ॐ विश्वं व्यापिनमादिदेवमालं नित्यं परं निष्कळं नित्योद्बुद्धसहस्रपत्रकमले लुप्ताक्षरे मण्डपे नित्यानन्दमयं निलयं सत्यं शिवं स्वप्रभं ध्यायेद्धं स्वपदं परात्परधरं स्वच्छन्द सर्वाङ्गमम् ായണ പരമഗുരു മാനസികരാഗദ്വേഷനിർമ സദാ സദ്ഗുരുഭക്തിവർദ്ധ്യർം സമസ്ത ദുർദക്ഷയാത്രം സാധുജന പഞ്ചര്യാോഗ്യസമൃദ്ധ്യർംദേശയാനന്ദ പരബ്രഹ്മ സാുജ്യപ്രാപ്ർം इदं पूर्णं पुष्पाञ्जलिं समर्पयामि ॐ ब्रह्मणे मूर्तिमते श्रुजानां शुद्धिहेतवे नारायणयतीन्द्राय तस्मै श्रीगुरवे नमः नमो भगवते नित्यशुद्धमुक्तमहात्मने नारायणयतीन्द्राय तस्मै श्रीगुरवे नमः महनीयचरित्राय मम नारायणयतेन्द्राय श्री गुरवे मम शिशिरी कुर्वते शान्दे शिष्यसंजया शिष्यसञ्जया ब्रह्मविद्या गोविदाय तस्मै गुरवे मम वादिना ्यमाला मौनभाजिने सर्वलोगारूपाय तस्मै श्रीगुरवे नमः यस्य न कल्पते सिद्ध्यैर्पादाम्बुजरजोलभ नारा तस्मै श्रीगुररे नमः ॐ शिवगिरिशिखराग्रे दिव्यपद्मासमस्तम् वरदमभयहस्तं पापविध्वं सपादम् सुजननिगरसेव्यं चारुकारिण्यनेत्रम् कलिकलुषविनाशं न वि नारायणाद्यम् ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्यासम्प्रदायकर्तृभ्यो वंशरचिभ्यो महो महद्भ्यो नमो गुरुभ्यः सर्वोपप्लवरैदप्रज्ञानधनप्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि ॐ देववेदान्तलक्ष्यार्थो भगवानदिमांश प्रणम्य दे महाभाहो नारायण इतिश्वर श्रीमन्नारायणस्वामि पदाम्बुजरजकण सेव्यदे ज्ञानसिद्ध्यर्थम् मोहामयमहौषधम् नमामि नारायण पादपङ्गजम् करोमि नारायण पूजनं सदा वदामि नारायण नाम नर्मलम् स्मरामि नारायण तत्त्वमव्ययम् ॐ त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्याद्रवणं त्वमेव त्वमेव सर्वं मम देव ॐ अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारण्यभावेन रक्ष रक्ष महागुरु रक्ष रक्ष महागुरु रक्ष रक्ष महागुरु ॐ ॐकायेन वाचा मनसेन्द्रियर्वाच बुद्ध्यात्मना <us> वा हृदये स्वभावात् करोमि यद्यत् सकलम् परस्मै नारायणाय नारायणायवि समर्पयामि ॐ श्रीनारायणा समर्पयामि ॐ सर्वं सर्वम् श्रीनारायणा समर्पयामि ॐ सदोमा सद्गमया मा ज्योदर्गमया मृत्यो मा अमृतं गमय ॐ लोका समस्ता सुखिनो भवन्तु ॐ लोका समस्ता सुखिनो भवन्तु ॐ लोका समस्ता सुखिनो भवन्तु ॐ पूर्णमिदं पूर्णात् पूर्णमुदच्छ पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते पुर्ना ॐ शान्ति शान्ति शान्तिः ॐ तत्सत् श्रीनारायणगुरुवर्पणमस्तु